ಶುಭೋದಯ ಎಲ್ಲರಿಗೂ. ಇಂದು ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ. ಈ ಚತುರ್ಥಿಯ ದಿನ ಗಣೇಶನ ಈ ಮಂತ್ರವನ್ನು ಕೊನೆವರೆಗೂ ಕೇಳಿ ನಿಮ್ಮ ಎಲ್ಲ ಸಂಕಷ್ಟಗಳು ನಿವಾರಣೆಯಾಗಿ ಉತ್ತಮ ದಿನ ಬರಲಿವೆ. ಹಾಗಾಗಿ ಈ ಸಂಕಷ್ಟಹರ ಗಣಪತಿ ದಿನದಂದು ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ತಪ್ಪದೇ ಕೇಳಿ. ಅದೃಷ್ಟ ನಿಮ್ಮ ಮನೆ ಬಾಗಿಲಿಗೆ ಬರುತ್ತದೆ. ಶುಭ ದಿನ. ಗಜಾನನ ಪದ್ಮಾರ್ಕಂ ಗಜಾನನಮಹರ್ನಿಶಂ ಅನೇಕದಂತಂ ಭಕ್ತಾನಾಂ ಏಕದಂತಂ ಉಪಾಸ್ಮಹೇ. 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 ಗಜಾನನ ಪದ್ಮಾರ್ಕಂ ಗಜಾನನಮಹರ್ನಿಶಂ ಅನೇಕದಂतं ಭಕ್ತಾನಾಂ ಏಕದಂತಂ ಉಪಾಸ್ಮಹೇ. गजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। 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 गजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे।